नवकञ्जलोचन कञ्जमुखकर कञ्जपदकञ्जारूढं कान्दर्पयगणित अमितच्छविनवनीलनीरदसुन्दरम् पटपीठमानहुतडितरुचिशुचिनोमि जनकसुतावरम् भजो दीनबन्धुदिनेश दानव दैत्यवंशनिकन्दनम् रघुनन्द आनन्दकन्द कौसलचन्द दशरथनन्दनम् शिरमुकुटकुण्डलतिलकचारु उदारु अङ्गविभूषणम् आजानुभुज सरचापधर सङ्ग्रामजितखरदूषणम् इति वदति तुलसीदास शङ्कर शेषमुनिमनरञ्जनम् मम हृदय कञ्जनिवास कुरु कामादिखलदलगञ्जनम् मन जाहि राखे यो मिलहि सोवर सहज सुंदर सामरो करुणा निधान सुजान शील स्नेह जानत रामरो एहि भांति गौरी अशीष सुनसिय सहित हिय हरषितयले तुलसी भवानी पूजी गुनि गुनि मुदित मन मंदिर चली श्री रामचंद्र कृपालु भज मन हरण भव भय दारुणम् नव कंजलोचन कंज मुख कर कंज पद कंजारूढ़म् श्री रामचंद्र कृपालु भज मन हरण भव भय दारुणम् नव कंजलोचन कंज मुख कर कंज पद कंजारूढ़म्। नमो नमः सर्वेषां कृते। अहमेकं गीतं वदामि। श्लोकानि एका गीतं गायति। आमां सम्यक् शीघ्रम्। भुवनमण्डले नवयुगमुदयतु सदा विवेकानन्दमयम्। भुवनमण्डले नवयुगमुदयतु सदा विवेकानन्दमयम्। सुविवेकमयं स्वानन्दमयम्। तमोमयं जनजीवनमधुना निष्कृतालस्यग्रस्तम्। रजोमयमिदं किं वा बहुधा क्रोधलोभमोहाभिहतम्। भक्तिज्ञानं कर्म विज्ञानै भवतु सात्विकोद्योतमयम्। भुवनमण्डले नवयुगमुदयतु सदा विवेकानन्दमयम्। भुवनमण्डले नवयुगमुदयतु सदा विवेकानन्दमयम्। सुविवेकमयं स्वानन्दमयम्। वहनी वायुजलबलविवर्धकं पाञ्चभौतिकं विज्ञानम्। तलनिधितलमगगनमण्डलं करतलफिलमफलमविव कुर्वाणम्। तीक्षुविकीर्णं मनुजकुलमिदतं घटयतु चैककुटुम्बमयम्।
भुवनमण्डले नवयोगमुदयतु सदा विवेकानन्दमयम् सुविवेकमयं स्वानन्दमयम् सगुणाकारं ह्यगुणाकारम् एकाकारमनेकाकारं भजन्ति ये भजन्तु देवं स्वस्वनिष्ठया विमर्शरम् विश्वधर्ममिममुदारभावं प्रवर्धयतु सौहृदायम् भुवनमण्डले नवयोगमुदयतु सदा विवेकानन्दमयं स्वानन्दमयं सुविवेकमयम् भुवनमण्डले नवयोगमुदयतु सदा विवेकानन्दमयं सुविवेकमयं स्वानन्दमयम् नमो नमः। महोदय एक निमेषं पर्यन्तम् आगच्छति अहम् अन्य कोऽपि जनाः अस्य वन्दनागारः अन्ये के सन्ति? हंहो चिन्मयचित्तचन्दमणयः संवर्धयाद्रम्रसान् रे शैर्निर्विटार कविते मास्मत्प्रकाशी भव उल्लासाय विचारवीचिनिलया लङ्कारवारानिधे चन्द्रालोकमयं स्वयं विगन्ते पीयूत्सवार्षः कृते युक्ता स्वाञ्जलसद्रसैकवसतिः साहित्यसारस्वत श्रीराम्भोरियगाधतां पदत सेव्यः समाश्रीयताम् श्रीरस्मादुपदेशकौशलमयम् ईयुषमास्मज्जगत् जागद्भासुरपद्मके सरयसः शीतांशुरास्माद्बुधा उच्चैरस्यति मन्दतामरसताम् जाग्रत्कलङ्कैरव ध्वंसं हस्तयते क्षया सुमनसा उल्लासिनी मानसे विश्वोद्यन्मदनासना चिरमला लोकत्रयीदर्शिका सा नेत्रकृतैव खण्डपरशोर् वाग्देवता जीवयतु वाग्देवता जीवयतु। नमो नमः। हरि ओम नमो नमः। नमो नमः महोदय। नमो नमः महोदय। सर्वेभ्यो नमः। ओम गजाननं भूतगणातिसेवितं कपित्थजम्बूफलचारुभक्षणम् उमासुतं शोकविनाशकारकं नमामि विघ्नेश्वरपादपङ्कजम् कर्पूरगौरं करुणावतारं
संसारसारं भुजगेन्द्रहारं सदा वसन्तं हृदयारविन्दे भवं भवानी सहितं नमामि। या कुन्देन्दुतुषारहारधवला या शुभ्रवस्त्रावृता या वीणावरदण्डमण्डितकरा या श्वेतपद्मासना या ब्रह्माच्युतशङ्कर प्रभृतिभिर्देवैः सदा वन्दिता सा मां पातु सरस्वती भगवती निःशेषजाड्यापहा। शुक्लां ब्रह्मविचारसार परमाम् आद्यां जगद्व्यापिनीं वीणापुस्तकधारिणीमभयतां जाड्यान्धकारापहाम्। हस्ते स्फाटिकमालिकां विदधतीं पद्मासने संस्थितां वन्दे तां परमेश्वरीं भगवतीं बुद्धिप्रदां शारदाम्। सरस्वती वंदना करो तो अन्य जना। आम महोदय आम करो। या कुन्देन्दुतुषारहारधवला या शुभ्रवस्त्रावृता या वीणावरदण्डमण्डितकरा या श्वेतपद्मासना या ब्रह्माच्युतशङ्कर प्रभृतिभिर्देवैः सदा वन्दिता सा मां पातु सरस्वती भगवती निःशेषजाड्यापहा। शुक्लां ब्रह्मविचारसार परमाम् आद्यां जगद्व्यापिनीं वीणापुस्तकधारिणीम् अभयदा जाड्यान्धकारापः। हस्ते स्फटिकमालिकां विदधतीं पद्मासने संस्थितां वन्दे तां परमेश्वरीं भगवती बुद्धिप्रदां शारदा। नमो नमः। अस्तु अत्र लट्लकारः कम्पधातुः पठतु किं लिखितमस्ति। महोदय वदतु वदामि। वदतु। एक कंप धातु एक वचनं द्विवचनं बहुवचनं। प्रथम पुरुष चोरः कंपते चोरौ कंपेते चोराः कंपन्ते। मध्यम पुरुषः त्वं कंपसे यूयां कंपेथे यूयं कंपध्वे। उत्तम पुरुषः अहं कंपे आवां कंपावहे वयं कंपामहे। भाष धातु नेता भाषते नेता भाषते जनकल्याणस्य भाष वार्तां भाषते। नेतारौ जनहितवार्तां भाषेते। नेतारः जनहितवार्तां
भाषन्ते नेतारः जनप्रियवार्तां भाषन्ते नेतारः यथा भाषन्ते तथा ते प्रायः कुर्वन्ति अथवा कदाचित् भाषणमेव भवति कार्यं न भवति नेतारः भाषन्ते त्वं भाषे युवां किं भाषेथे यूयं भाषध्वे अहं संस्कृत भाषया भाषे अहं संस्कृत भाषया भाषे त्वं हिंदी भाषया भाषसे युवां हिंदी भाषया भाषेथे आवां संस्कृतेन भाषामहे वयं संस्कृतेन भाषामहे यूयं किमर्थं संस्कृतेन न भाषध्वे यूयं किमर्थं संस्कृतेन न भाषध्वे अर्थम् अवगच्छते अर्थः अवगम्यते वा उत्तमं सामान्य संस्कृतम् अस्ति तो हिंदी समीपमेव अस्ति प्रायः 60% शब्दाः हिंदी भाषायाः संस्कृतात् एव भवन्ति एव यदि संस्कृतं जानीमः व्याकरणं जानीमः तदा हिंदी भाषा स्वयमेव आगच्छति अथवा अन्या भाषा अपि बहु सरलतया आगच्छति यदि विश्वस्य या कापि भाषा पठनीया भवति तो मूलं संस्कृतम् अस्ति सर्वप्रथमम् अस्माभिः संस्कृतम् अध्येतव्यम् तत्पश्चात् अन्या सर्वाः भाषाः स्वयमेव आगच्छन्ति कारणमस्ति सर्वासां भाषाणां माता अस्ति जननी अस्ति संस्कृतम् संस्कृत भाषा सर्वासां भाषाणाम् उत्पत्तिकर्त्री अस्ति उत्पादिका अतः वयं मूलं जानीमः यथा वृक्षस्य मूले यदि सिंचनं कुर्मः तदा किं भवति वृक्षः पुष्पितः पल्लवितः भवति वृक्षः फलं प्रददाति अतः भाषायाः क्षेत्रे संस्कृतं यदा वयं भाषामहे संस्कृतेन भाषामहे तो संस्कृत विषये यदा अध्ययनं कुर्मः तदा अस्माकं मौलिक ज्ञानं भवति भाषा नाम भाषणम् अर्थात अत्र संभाषण कक्षा चलति प्रायः विद्यालयेषु संभाषण कक्षा न चलन्ति विद्यालयेषु केवलं पुस्तकस्य पठनं टिप्पणी पुस्तिकायां लेखनं परीक्षायां लेखनम् अथवा मौखिकी परीक्षा भवति अल्परूपेण भाषणम् परन्तु अभ्यासे अस्माकं भवेत् सम्भाषणम् एतदर्थं पूर्वं सर्वप्रथमं कार्यं श्रवणम् यदि कश्चित् वक्ता संस्कृतेन भाषणं ददाति संस्कृतेन वदति अथवा संस्कृतेन भाषते यदि कश्चित् वक्ता संस्कृतज्ञः संस्कृतेन भाषते तदा तस्य वचनं श्रुत्वा श्रुत्वा शनैः शनैः यथा शिशुः मातुः वचनं श्रुत्वा शनैः शनैः अनुकरणं करोति तस्य मनसि संस्काराः जायन्ते श्रवणसंस्काराः
तत्पश्चात संभाषण संस्काराः स्वयमेव आगच्छन्ति। संभाषण क्षमता स्वयमेव विकसिता भवति। अतः सर्वप्रथमं कार्यम् अस्ति ध्यानपूर्वकं यः कश्चित् तस्य श्रवणं ध्यानेन करणीयम्। प्रथमं कार्यं। द्वितीयं कार्यं भाषणं। तृतीयं कार्यं पठनं, पुस्तकस्य पठनं। चतुर्थं कार्यं लेखनम्। एवं 4 सोपानानि भवन्ति भाषायाः विकासस्य। भाषायाः सर्वांगीणः विकासः कदा भविष्यति? यदा 4 सोपानानां तत्र समावेशः भविष्यति। अतः सर्वप्रथमं कार्यम् अत्र चलति। कश्चित् वदति, सर्वे ध्यानेन शृण्वन्ति, पुनः संभाषणस्य प्रयत्नं कुर्वन्ति। तो एवमेव क्रमः अस्ति। अतः एतादृश्याः कक्षायाः अति महत्त्वम् अस्ति। ऑनलाइन अपि गृहे उपविश्य एव सर्वे जनाः पठितुं शक्नुवन्ति। तो ध्यानस्य आवश्यकता अस्ति, समयदानस्य आवश्यकता अस्ति। समयं ददातु, ध्यानेन पुनश्च अन्य समये किञ्चित् लिखतु, अभ्यासं करोतु, स्मरतु इत्यादि। तो भास धातु भाषते। भाषते अर्थात वदति। भाषेते वदतः। भाषन्ते वदन्ति। भाषसे भाषसे वदसि। भाषेथे वदथः। भाषध्वे वदथ। भाषे वदामि। भाषावहे वदावः। भाषामहे वदामः। वयं वदामः। किं वदामः? वयं वदामः। वयं वदामः अथवा वयं भाषामहे। वाक्यं समानम्। वाक्यद्वयम् एक समानम्। वयं वदामः अथवा वयं भाषामहे। तो भाष धातु अर्थात वद धातु प्रायः समानार्थक अथवा वच धातु। वक्ति, नेता वक्ति, नेता वदति, नेता भाषते। प्रकारत्रयम्। तो एक बारं पठतु किं लिखितम् अस्ति। कः पठति? वदतु। नेता भाषते, नेतारौ भाषेते, नेतारः भाषन्ते, त्वं भाषसे, युवान् भाषेथे, यूयं भाषध्वे, अहं भाषे, आवां भाषावहे, वयं भाषामहे। अस्तु, अग्रे चलामः। कालः तु न्यूनः अस्ति, परन्तु आधारभूतः अस्ति, अतः अधिकः समयः गच्छति। अकारान्त पुल्लिङ्ग शब्दाः। देव अन्ते पश्यामः अ अस्ति। देव शब्दस्य अन्ते कः स्वरः अस्ति? अकारः। अकारः अस्ति। तो देवः, देवौ, देवाः इति रूपं चलति। नरः, नरौ, नराः। वदतु कश्चित् स्वयमेव एक पंक्ति वदतु। महोदय। वदतु। देवः, देवौ, देवाः। नरः, नरौ, नराः। नृपः, नृपौ, नृपाः। बालकः, बालकौ, बालकाः। विद्यालयः, विद्यालयौ, विद्यालयाः। वृक्षः, वृक्षौ, वृक्षाः। छात्रः, छात्रौ, छात्राः। रामः, रामौ, रामाः। श्यामः, श्यामौ, श्यामाः। मोहनः, मोहनौ, मोहनाः। सोहनः, सोहनौ, सोहनाः। उत्तमम्।
तो सोहन तेषां शब्दानाम् उच्चारणेन अ अस्ति येषां शब्दानाम् उच्चारणेन अन्ते अ प्राप्यते अकार अर्थात केवलम अ तो ते अकारांत शब्दाः कथ्यन्ते अकारांत पुनश्च पुल्लिंग शब्दाः तारा अकारांत पुल्लिंग शब्दाः उदाहरणम् अत्र लिखितम् अस्ति देव नर नृप बालक त क यदा वदामः तर्हि अ अन्ते श्रूयते विद्यालय वृक्ष तो अन्ते अ अस्ति अतः अकारान्त इकारान्त किं भवति स्वयमेव वदतु इकारान्त पुल्लिंग शब्दस्य उदाहरणम् नदी नदी दीर्घ इकार अस्ति अत्र ह्रस्व इकार स्त्रीलिङ्ग अस्ति अत्र पुल्लिङ्ग अस्ति चिन्तयतु रवि रवि कपिः लेखनी लेखनी भवति तो दीर्घ इकार भवति अग्रे पुनः स्त्रीलिङ्गे अत्र सर्वत्र पुल्लिङ्ग चलति रवि कपिः बन्दर कपिः तो कपिः कविः पुल्लिङ्ग शब्द गिरिः पर्वतः गिरिः अर्थात् पर्वतः पुल्लिङ्ग शब्द पुल्लिङ्ग शब्दानां सूची कुर्मः अत्र पठतु कः पठिष्यति न अन्य बहवः न पठन्तु दृष्ट्वा न पठन्तु परन्तु अन्य पठतु अनमोल द्विवेदी पठतु ये न पठन्ति कदाचित् ते अपि अभ्यासं कुर्वन्तु किं लिखितम् अस्ति पठतु अनमोल द्विवेदी जी दृष्ट्वा देख करके पढ़ें कृष्णकांत जी पढ़ेंगे पढ़ें कविः सारथिः यतिः कपिः हरिः अतिथिः सेनापतिः नरपतिः तो इकारा पुल्लिंग शब्दानां महोदय समापन महोदय अरे किमर्थं भवति उदय अहं वदामि वदतु उदय शंकर जी गिरि कवि सारथि रथिः कपिः हरिः अतिथिः सेनापतिः नरपतिः महोदय अरे किमर्थं अरिः अर्थात शत्रु शत्रु शब्दस्य महोदय यतिः अरिः यतिः यतिः अतिथिः सेनापतिः नरपतिः सेनापतिः नरपतिः नरपतिः अर्थात राजा अतिथि यतिः सन्यासी सारथिः यथा श्रीकृष्णः सारथी अर्जुनस्य कविः गिरिः इत्यादि अग्रे चलामः इकारान्त पुल्लिंग शब्दानाम् एकवचनस्य प्रयोगाः यति शब्दस्य मुनिः साधुः यतिः मुनिः यति रामायणस्य लेखकः वाल्मीकिः अस्ति रामायणस्य लेखकः वाल्मीकिः रामायणस्य लेखकः कः अस्ति वाल्मीकि यदि प्रश्नं करोमि
रामायणस्य लेखकः कः अस्ति? तो रामायणस्य लेखकः वाल्मीकिः अस्ति। एवं पुनः रामायणस्य लेखकः कः अस्ति? रामायणस्य लेखकः वाल्मीकि अस्ति। हिमालय गिरिः अस्ति। तो गिरि शब्द से प्रयोग पर्वत। कः शृणोति? हिमालय गिरि। हिमालय कः अस्ति? अस्ति। कः शृणोति? आचार्यः कथां श्रावयति, कपिः ध्यानेन शृणोति। कपिः तो अर्थात कपिः इकारांत शब्दः अस्ति, पुल्लिंग शब्दः अस्ति। गिरिः पुल्लिंग शब्दः। वाल्मीकि पुल्लिंग शब्दः अस्ति। निम्नलिखित वाक्यानि पठन्तु। कविः भूमिका वदतु, पठतु। कवि काव्यं लिखति, गिरिः अस्ति, ऋषिः ध्यायति, कपिः वृक्षम् उपविशति, यतिः मन्त्रं जपति, अरिष्यति, सारथिः रथं नयति, अतिथिः भोजनं करोति, सेनापतिः पूजयति, नरपतिः आदिशति। अन्य जन उदय जी, उदय शंकर जी। कवि काव्यं लिखति, गिरिः अस्ति, ऋषिः ध्यायति, कपिः वृक्षम् उपविशति, यतिः मन्त्रं जपति, अरिष्यति, सारथिः रथं नयति, अतिथिः भोजनं करोति, सेनापतिः क्रुध्यति, नरपतिः आदिशति। इकारांत शब्दाः सन्ति। अन्यजनः कश्चित् वदति? वदतु हर्ष पांडे जी। कविः काव्यं लिखति, गिरिः अस्ति, ऋषिः ध्यायति, कपिः वृक्षम् उपविशति, यतिः मन्त्रं जपति, अरिष्यति, सारथिः नयति, अतिथिः भोजनं करोति, सेनापतिः पूजयति, नरपतिः आदिशति। कः आदिशति? नरपतिः आदिशति। कः क्रुध्यति? सेनापतिः क्रुध्यति। कः भोजनं करोति? अर्थात इकारान्तः अस्ति परन्तु पुल्लिङ्गः। पुल्लिङ्गः अर्थात कः आगच्छति। कः रथं नयति? सारथी रथं नयति। सारथी रथं नयति। कः ईर्ष्यति? कः मन्त्रं जपति? कः वृक्षम् उपविशति? कः ध्यायति? कः अस्ति? कः काव्यं लिखति? इकारांत शब्दानाम् उदाहरणानुसारं वाक्येषु प्रयोगं कुर्वन्तु। यथा कविः एक वाक्यं रचयतु। कविः काव्यं लिखति, एक वाक्यम् अभवत्। पुनः कपिः एक शब्दः अस्ति, तो कपिः शब्दस्य प्रयोगं करोतु, एक वाक्यं चिन्तयतु। जितेन्द्र जी वदतु। कपिः कपिः आम्रफलं खादति। स्वयमंसा किमपि वाक्यं वदतु। कपिः किं करोति? कूर्दति। कपिः कूर्दति। उत्तमम्।
कपिः कूर्दते उत्तमं कूर्दते रूपद्वयं चलति पुनः रविः कपिः धावति हाँ चलति रविः उदयति रविः उदेति रविः धावति रविः धावति यदि बालकः अस्ति प्रतिदिनं रविः सूर्यः अस्ति तर्हि उदेति रविः उदेति अथवा उदयति रविः उदयति उदेति अपि उदयति अपि व्याधिः दृश्यति व्याधिः भवति दृश्यति भवति व्याधिः औषधं खादति व्याधिः अस्ति भूपतिः विसर्गः भवेत् अनुशासनं करोति रवि प्रतिदिनं उदेति रवि प्रतिदिनम् उदेति सत्यं प्रतिनिधिः भूपतिः अस्ति अयोध्यायाः भूपतिः आसीत् कः राजा रामायाः भूपतिः रामचन्द्रः अयोध्यायाः भूपतिः आसीत् आसीत् अस्ति महोदय ध्वनिः वदतु ध्वनिः आगच्छति ध्वनिः कुतः आगच्छति कहाँ से ध्वनिः कुतः आगच्छति कर्णपिशाचिनी द्वारा ध्वनिः उपाधिः ध्वनिः प्रसरति उपाधिः मम उपाधि द्विवेदी अस्ति द्विवेदी अस्ति उत्तमम् उपाधिः अस्ति सः उपाधिं प्राप्तवान् जलधिः जलधिः अर्थात समुद्रः जलधिः अर्थात समुद्रः मम परितः जलधि अस्ति जलधिः अस्ति भारतस्य दक्षिणभागे जलधिः अस्ति नाम किम् अस्ति मम हरिः जितेन्द्रमिश्रा आसीत् तो इदानीं नास्ति उत्तमं पूर्वम् आसीत् कदापि अन्यजना वदतु जलधिः जलपूर्णः अस्ति जलधिः जलपूर्णः अस्ति जलपूर्णः जलधिः विशालः अस्ति जलधिः महाजलधिः प्रशांत महाजलधिः हिंद महाजलधिः इत्यादि नाम अस्ति अग्निः प्रज्वलति उत्तमम् असिः खड्गः खड्गः अर्थात हिंदी भाषा तलवार असिः असिः सेनापति किं करोति सेनापतिः मम पार्श्वे असिः अस्ति सुन्दरम् उदयशङ्करस्य पार्श्वे असिः अस्ति अरिः अर्थं किम् अहम् उत्तरं वदतु शत्रुः रामस्य अरिः रावणः आसीत् कृष्णस्य अरिः कंसः आसीत् उत्तमम् अन्य तस्य मातुलः आसीत् अरिः पशुः अरिः सिंहः आसीत् मनुष्यस्य अरिः मनुष्यस्य अरिः तस्य मनः अस्ति आलस्यं मनुष्यस्य हरिः आलस्य रिपुः
शरीरस्थो महान रिपुः आलस्यम ही शरीरस्थो महान शरीरस्थो नास्तु हरि रिपुः कृष्णस्य हरिशिशुपालः आसीत् हाँ तो उत्तमं तो अस्मिन् पाठे एवम् आसीत् ईकारान्त शब्दाः भवन्ति प्रथमा एकवचने रूपमस्ति कर्ता रूपेण कार्यं कुर्वन्ति उकारान्त यथा साधु साधुः साधु साधव तरुः तरु तरवः तरु अर्थात वृक्ष तो आम्र तरुः अस्ति आम्र तरु पुनश्च भिक्षुः याचति भिक्षुः तो अन्ते उ अस्ति तरुः भिक्षुः शिशुः किं करोति पश्यति शिशुः पश्यति शिशुः कः पश्यति शिशुः पश्यति शिशुः पश्यति शिशुः कथं प्रतीयते पश्यति दर्श्यते शोभते शिशुः शोभते शिशुः सुन्दरं प्रतिभाति शिशुः हस्ति शिशुः हसति तो शिशुः पश्यति शिशुः शयनं करोति शयनं न क्रीडति अथवा चलत् गुरुः उकारान्त गुरुः किं करोति बालकान् पाठयति पाठयति भानुः भानुः प्रतिदिने उदयति भानुः अर्थात उदयति रविः पठतु एकवारं भानुः प्रतिदिनम् उदयति भानुः पूर्व दिशायाम् उदयति भानुः पूर्वदिशि उदेति विष्णु सर्वेषाम् आशीर्वादं ददति ददाति भानुः मरीचिमालिनः अस्ति भानुः अर्थात सूर्य विष्णुः किं करोति विष्णुः नृत्यति विष्णुः विष्णुः सर्वं विष्णुः लोकं पालयति विष्णुः सर्वजगतपालनं करोति संसारस्य पालनं पोषणम् अथवा विष्णुः लोकं पालयति भिक्षुः किं करोति याचते भिक्षां याचति या भिक्षुः याचति ईशुः ईशुः अर्थात ईश्वरं बाणः गन्ना बाणः ईक्षुः गन्ना भवति बाणः ईशुः अर्थात ईशु ईशवः अर्थात बाणौ बाणः ईशु ईशवः समान अर्थ तो ईशुः अर्थात बाणः धनुषः ईशुः अर्थात बाणः तो ईशुः ईशुः पञ्च ईशुः अस्ति योद्धा पञ्च ईशवः अस्ति धनुर्धरः धनुर्धरः पञ्च ईशवः सन्ति साधुः साधु किं करोति कृष्णकांत जी वदतु साधु कल्याणं करोति अन्य जना पठतु तरुः जितेंद्र जी वदतु तरुः को अर्थः तरुः वृक्षस्य अपरं नामम् अस्ति आम् तरुः वृक्षस्य अपरं नाम उत्तमं तरुः फलं ददाति तरुः फलं ददाति सुन्दरं परशुः तरुः काष्ठं ददाति परशु अर्थात परशु अस्त्रम् अस्ति परशु अर्थात टंकः कुल्हाड़ी अथवा फरसा हिंदी भाषा
तो परशु परशुराम, एकः परशु अस्ति। परशुरामः परशुं धरति स्म। स्म यदा योजयामः तर्हि भूतकाले अर्थं ददाति। वर्तमान कालस्य परशु अस्त्रम् अस्ति। परशुः अस्त्रम् अस्ति। मम पार्श्वे परशु अस्ति। परशुः अस्ति। दयालुः, मेरे पास दयालु अस्ति। दयालुः, रामः दयालु आसीत्। रामः दयालु, महोदय दयालु अस्ति। उत्तमम्, सुन्दरम्। मोदी दयालु अस्ति। श्री नरेंद्र मोदी महोदयः दयालुः अस्ति। उकारान्त पुल्लिंग शब्दानां प्रथमा एकवचने केषाञ्चन पदानाम् अभ्यासं कुर्मः। प्रथमा एकवचनं गुरुः, गुरुः शिक्षयति, भानुः उदयति, विष्णुः पालयति, भिक्षुः याचति, ईशुः निस्सरति, साधुः गच्छति, तरुः फलं ददाति, परशुः भासते। दयालुः उत्तमम् अस्ति। तरुः फलानि ददाति, दयालुः दयां करोति इत्यादि। अग्रे पठतु। कः पठिष्यति? वदतु। गुरु छात्रान् पाठयति, शम्भुः दैत्यान् संहरति, विष्णुः सर्वान् पालयति, भानुः सूर्य उदेति, भिक्षुः भिक्षां याचति, इक्षुः अधः पतति, साधुः दयालुः अस्ति, परशुः जले पतति, तरुः आपते तिष्ठति, च भीरुः अस्ति। भीरुः अर्थात् कायरः। अन्यजना लक्ष्मी देवी पठतु। गुरुः छात्रं पठति, शिवः दैत्यं संहारं करोति, संहरति, विष्णुः सर्वान् पालयति, भानु उदयति, भिक्षुः भिक्षा याचति, भिक्षु भिक्षां याचति, ईशुः अथ पतति, साधुः दयालुः अस्ति, परशु जले पतति, तरुः आतपे तिष्ठति, सः भीरुः अस्ति। सुन्दरम्। अग्रे चलामः। हिन्दुः पठतु। उदय जी। हिन्दुः रिपुः बन्धुः पशु बाहु सुनु पुत्र शिशु गुरु तरुः भिक्षु विष्णुः। मिलिंद जी, मिलिंद कावलापुरे। हिन्दुः रिपुः बन्धुः पशुः बहुः। ये वाक्यं वदतु। यथा जन्तुः एक शब्दः अस्ति, वन्य जन्तुः वने भ्रमति, एक वाक्यं। तथैव हिन्दुः भारते निवसति, वाक्यं। वदतु, स्वमनसा रचयतु। हिन्दुः भारते निवसति। ऋतुः मम राष्ट्रं हिन्दू राष्ट्रं भवति। मम राष्ट्रं हिन्दू राष्ट्रं भवति। अहं हिन्दुः अस्मि। प्रथमा एकवचनं सन्दीपः मम बन्धुः अस्ति। रिपुः अर्थः शत्रुः, हरिः। रिपुः शत्रुः, हरिः समानम्। रिपुः अर्थात् शत्रु। तो शिवस्य शत्रुः, शिवस्य रिपुः कः आसीत्? जलन्धरः। जालन्धरः रिपुः आसीत्। तो शिवस्य रिपुः जालन्धरः शिवस्य रिपुः आसीत्। अन्य अपि रावणस्य रिपुः रामः आसीत्। उत्तमम्। बन्धुः भ्राता, बन्धु। मम बन्धुः जितेन्द्र मिश्रा अस्ति। उत्तमम्। पशुः मम एकः बन्धुः अस्ति। सुन्दरम्। पशुः जङ्गले पशुः आसीत्।
विसर्गा भवेत् हाँ पशु वानरः एकः पशुः पशुः अस्ति हाँ। बाहुः सोनू महोदय को अर्थ अस्ति हाँ सूनुः अर्थात पुत्रः हाँ सुंदरम सूनुः अथवा पुत्रः तो सूनुः कस्य सूनुः गणेशः कस्य सूनुः गणेशः शिवस्य शिवस्य सोनुः शिवस्य सूनुः हाँ आसीत् हाँ अतः पुत्रः अपि अस्ति। अस्ति हाँ शिशुः आसीत् आसीत् नास्ति हाँ हाँ सदैव भवति हाँ शिशुः रामस्य सूनुः लवः अस्ति रावणस्य शिशुः अक्षयकुमारः आसीत् हाँ गुरुः शिशुः क्रीडति रामो बाल्यकाले शिशुः आसीत् हाँ बाल्यकाले शिशुः आसीत् हाँ चलतु उत्तमं गुरुः भवान् गुरु मम गुरु भवतः आसीत् अस्ति आम् आम् तो भवतां मम गुरुः अस्ति भवान् अस्ति सर्वे जनाः सन्ति मम शिक्षकः गुरुः अस्ति आम् गणेशः शिवस्य सूनुः अस्ति उत्तमं गुरुः भवान् मम गुरुः अस्ति जना विश्वामित्रः कस्य गुरुः आसीत् विश्वामित्र रामस्य गुरुः आसीत् वसिष्ठः कस्य गुरुः कस्य गुरुः वसिष्ठ राजा दशरथ राजा दशरथस्य राज्ञः दशरथस्य महोदय कुलगुरु आसीत् वसिष्ठः कुलगुरु आसीत् तरु मम उद्याने तरु अस्ति शिशुः विद्यालयं गच्छति शिशुः विद्यालयं पठति शिशुः क्रीडति शिशुः हसति शिशुः लघु अस्ति अतः विद्यालयं न गच्छति मातुः पार्श्वे गच्छति माता पाठयति बालकः यदा भवति तदा गच्छति अथवा आंगनवाड़ी कार्यक्रमः भवन्ति तत् शिशुः तत्र क्रीडति पाठ गुरु माता शिशुं पालयति तरुः मम गृहसमीपे एकः तरुः अस्ति तरुः अस्ति आम्रतरुः आम्रवृक्षः मम गृहसमीपे एकः नारिकेलवृक्षः समुद्रस्य तटे नारिकेलतरुः भवति जम्बूफलं तरुः अस्ति जम्बू तरुः अस्ति भिक्षुः मम ग्रामे एक पीपल तरुः अस्ति पीपल अर्थात अश्वत्थः अश्वत्थ अश्व घोड़ा अश्वत्थ तरुः अश्वत्थ अर्थात पीपल अश्वत्थः अस्ति अथवा अश्वत्थ तरुः अस्ति मम परिसरे जम्बूतरुः अस्ति रोहिता भिक्षुः आसीत् उत्तमम् भिक्षुः बौद्ध संघे भवति बौद्ध भिक्षुः अस्ति यथा अस्ति भिक्षुः भिक्षवः बहवः भिक्षवः बौद्ध संघे भवन्ति विष्णुः जगत् पालयति विष्णुः जगत् विष्णुदेव अस्ति
विष्णु विश्वपाः अस्ति विश्वपा अस्ति विश्वं पालयति ऋकारान्त भ्रातृ भ्राता भ्रातृ अभिनेता पठतु किं लिखितमस्ति पठतु आम् राम लक्ष्मणस्य भ्राता अस्ति अभिनेता भाषते। अन्य जनः यः एकवारमपि न पठति सः पठेत्। आम् महोदय अहं पठामि। न अन्य जनः यः इदानीं पर्यन्तम् एकं वाक्यं न वदति सः वदेत्। सर्वे वदन्तु अत्र प्रायः एकवारं द्विवारं तु सर्वे वदन्तु। सतनाम सिंह वदतु। अहं पठतु। अनमोल जी वदतु। हाँ वदतु। अहं रामः लक्ष्मणस्य भ्राता अस्ति। अहं पठामि समर्थो पठामि मी राम पठामि रामः लक्ष्मणस्य तो भ्रातृमूल शब्द है। मूल शब्द भ्रातृ तो मूल शब्द से एक वचनम प्रथमा भ्राता भ्राता भ्रातरौ भ्रातरः। अहं पठामि महोदय। रामः लक्ष्मणस्य भ्राता अस्ति। उत्तमम्। अभिनेता भाषते। अभिनेता मूल शब्द अभिनेत्री। तो त्रि अर्थात रि अन्ते रि अस्ति मूल शब्दे स्त्रीलिंग अस्ति। अहं पठामि महोदय। वदतु। दाता भिक्षां ददाति। दाता भिक्षां ददाति। दाता दानं ददाति भिक्षां ददाति। तो दाता मूल शब्द दात्री त्रि अन्ते आन अस्ति एक वचने रूपं चलति परंतु मूल शब्द अस्ति दात्री त्रि यथा माता रूपं चलति। मूल शब्द अस्ति मातृ पिता रूपं चलति परंतु मूल शब्द अस्ति पितृ। तो दाता दात्री नेता नेत्री कर्ता कर्तृ विजेता विजेत्री अभिनेता अभिनेत्री। दात्री भिक्षां ददाति। तो दात्री मूल शब्द मम मनसि भवेत्। अत्र वक्तव्यम् अस्ति दाता एव परन्तु दृष्ट्या वयं मूल शब्द अस्ति दात्री। तो ऋकारांत शब्द है आकारांत नास्ति। दाता शब्द दाता पदम अन्ते तु अस्ति परन्तु शब्द मूल शब्द ऋकारांत अस्ति। अतः ऋकारांत आरंभे लिखितम् अस्ति पठतु। ऋकारांत पुल्लिंग शब्दाः एते शब्दाः जे चर्चा चलति ऋकारान्ताः सन्ति अन्ते आगच्छति परन्तु व्याकरणात्मक ज्ञानम् अस्ति ऋकारान्त। यथा भ्राता भ्रातृ अभिनेता अभिनेत्री दाता दात्री। अत्र पठतु। ऋकारान्त पुल्लिंग शब्दानां प्रथमा एकवचने केषाञ्चन पदानाम् अभ्यासं कुर्मः। कार्यक्षता पिता श्रोता नियंता ज्ञाता अध्येता भ्राता जामाता। उत्तमम्। अन्य जन अहं पठामि महोदय। वदतु। कार्यकर्ता पिता श्रोता नियंता ज्ञाता अध्येता भ्राता जामाता। ते शब्दाः कथं ऋकारान्ताः सन्ति अन्ते तु दृश्यते परन्तु ऋकारान्त भूमिका वदतु। ऋकारान्त मूल शब्द कार्यकर्त्री पितृ श्रोत्री नियंत्री ज्ञात्री अध्येत्री भ्रातृ जमात्री। उत्तमम्। हर्ष पांडे वदतु। कार्यकर्त्री पितृ श्रोत्री नियंत्री ज्ञात्री अध्येत्री भ्रातृ जमात्री। उत्तमम्। उमेश शब्द कार्यकर्त्री पितृ श्रोत्री नियंत्री ज्ञात्री अध्येत्री
भ्रातृ जामातृ उत्तमं तो एवं ज्ञानं भवेत् कि ऋकारान्त शब्दाः सन्ति अन्ते रि आम्, आम्, महोदय। रूपं यदा चलति तदा आ दृश्यते अस्तु महोदय। प्रथमा एकवचनम् अस्ति आ कार्यकर्ता कार्यकर्ता कार्यं करोति पिता किं करोति पिता पुत्रेण सह पिता गच्छति। पुत्र पुत्रेण सह पिता गच्छति। पुत्रं लालयति पिता पिता पुत्रं लालयति श्रोता किं करोति श्रोता कथां शृणोति नियन्ता नियन्ता अर्थात् परीक्षा नियंतः जाचयति श्रवणं करोति यः जनः नियन्त्रणं करोति नियमानां नियमानां पालनं कारयति अन्ये जनाः नियमानां पालनं कुर्युः एतदर्थं नियन्ता वदति कि सर्वे जनाः नियमानुसारं कार्यं कुर्वन्तु याता पठतु महर्षि चरकः ज्ञाता भाषते ज्ञानं जानाति महर्षि वेदव्यासः ज्ञाता अस्ति आसीत् भवान् संस्कृतस्य ज्ञाता आसीत् भवान् अस्ति इदानीं यदि अस्ति तर्हि अस्ति भूतकाले आसीत् विद्यार्थी अध्येता अस्ति उत्तमं भ्राता अहमपि अध्येता अस्मि अहम् अध्येता अस्मि उत्तमम् अहम् अध्येता अस्मि सः अध्येता अस्ति अध्येता असि अहं जामाता अस्मि भवान् ज्ञाता अस्ति भ्राता गृहे गच्छति जामाता दामाद जी भ्राता भ्राता गृहे आगच्छति भ्राता गृहम् आगच्छति यत्र गमनम् आगमनं भवति तत्र द्वितीया अर्थात ज्ञाता पठति आगच्छति जामाता गृहम् परश्वरे जामाता भ्राता परश्वः आगमिष्यति जामाता पठति जामाता अर्थात दामाद श्वशुरः भवति ओ जामाता जामाता गृहम् आगच्छति जामाता शोभते ऋकारान्त पुल्लिङ्ग शब्दानां प्रयोगाभ्यासाय निम्नलिखित वाक्यानि पठन्तु वदन्तु कृष्ण कुमार जी कृष्ण जो लोग पढ़ पाए वो लोग भी बोले बारी बारी से श्रोता कथां शृणोति श्री कृष्णः प्रद्युम्नस्य पिता अस्ति ब्रह्मा संसारस्य कर्ता अस्ति नियन्ता नियन्त्रयति चरकः आयुर्वेदस्य ज्ञाता अस्ति अध्येता स्वाध्यायं करोति लक्ष्मणः रामस्य भ्राता अस्ति गुरुः ज्ञानस्य दाता अस्ति रामः जनकस्य जामाता अस्ति उत्तमम् और लोग बोले अब क्या होगा बहुत लोगों की बात समझ में नहीं आ रही है लगता है कि तो हिंदी भी चाहते हैं लोग लेकिन 8 बजे के बाद ही कुछ 10 मिनट किया जा सकता है अध्येता का अर्थ क्या होगा हाँ वहाँ बोला नियंता अध्ययन करने वाला अध्येता हाँ अध्येत्री त्री कर्त्री अर्थात करने वाला
तो अध्येत्री अध्ययन करने वाला। हाँ, तो कार्यकर्त्री कार्य करने वाला, श्रोता सुनने वाला, पिता पालन पोषण करने वाला, कर्ता बनाने वाला, रचना करने वाला। हाँ कृष्ण किमस्ति कृष्णकांत जी पठतु अथवा वदतु। कार्यकर्ता कार्यं करोति, हाँ उत्तमम। श्रोता कथां शृणोति। श्रीकृष्णः प्रद्युम्नस्य पिता अस्ति, ब्रह्मा संसारस्य कर्ता अस्ति, नियन्ता नियन्त्रयति। चरकः आयुर्वेदस्य ज्ञाता अस्ति, आद्येता स्वाध्यायं करोति। उत्तमम्। लक्ष्मणः रामस्य भ्राता अस्ति। पठन्तु अग्रे चलामः। अद्य पाठः समाप्तः भवेत् 20 तो किञ्चित् 8:20 पर्यन्तं पठतु। ऋकारान्तपदानाम् उदाहरणानुसारं वाक्येषु प्रयोगं कुर्वन्तु। 8:20 को संस्कृत में कैसे बोलेंगे, कौन बताएगा? अहम महोदय। हाँ वदतु। विंशत्याधिक अष्टवादनं संजातः। हाँ उत्तम। विंशाधिक अथवा विंशत्यधिक अष्टवादन पर्यन्तं वयं पठामः। पदानां यथा हन्त्री महोदय ये शब्दः सम्यक् अस्ति। वदतु। इदानीं विंशत्याधिक अष्टवादनं संजातः सम्यक् अस्ति महोदय। न इदानीम् अष्टवादनं बस लघुवाक्यं वदामि। इदानीम् अष्टवादनं कः समयः प्रश्नः भवति, कः समयः, तो उत्तरं ददातु। अष्टवादनम्। इदानीमपि कथनस्य आवश्यकता नास्ति। मम प्रश्नमस्ति 8:20 का आपने पूछा था, उसका मैंने बताया। हाँ तो 20 अष्टवादन पर्यंतम वयं पठामः। तक बताना है तो पर्यंतम। और अगर हो रहा है तो संजाता है तो पुलिंग हो गया ना। और आपको पठामः अथवा पठस्यामि संजातम, तो यथा वादनम अस्ति नपुंसकलिंगे तथैव संजातम। अस्तु महोदय। महोदय पठामः अथवा पठिष्यामः। हाँ पठामः भविष्यकालस्य अपि सूचनां ददाति व्यवहारे सम्भाषणे। लट् लकारस्य वर्तमानकालस्य अपि वाक्यं वदामः तर्हि भविष्यकालस्य सूचनां ददाति। परंतु यदि भविष्यकालस्य मूलरूपेण कर्तुम् इच्छामः तर्हि पठिष्यामः अपि। तो ऋकारान्त पदानाम् उदाहरणानां और लोग बोले अपने मन की जो परेशानी हुई उसको बोले या पढ़ें पूछें कुछ। हाँ बोले। हाँ हर्ष पांडे पठत बोलो। अर्जुनः योद्धा अस्ति आसीत्। हाँ मंत्र सृष्टा सुंदरम हरता। हाँ कृष्णकांत जी बदल। अस्ति। हाँ गणेशः रावणः सीता हर्ता आसीत्। हाँ उत्तम। मंत्रष्टार्थं किम्? मंत्र दृष्टा मंत्रम अर्थात मंत्र अर्थात विचार से दर्शनम करोति। दृष्टा अर्थात दर्शनम करोति। यह सम्यक रूपेण उसके बारे में दर्शन करता है। दार्शनिक भवे दार्शनिक लोग क्या करते हैं, अपने ज्ञान नेत्र से दर्शन करते हैं विचारों का।
उनका एक अलग संसार है। तो ज्ञान चक्षुओं से, इस मानव के नेत्रों से नहीं, बाहरी नेत्रों से नहीं, अंदर के नेत्रों से जो दर्शन किया जाता है वह दर्शन है। तो विद्वान लोग दार्शनिक होते हैं, योगी, ऋषि, मुनि, ये सब दार्शनिक हैं। तो दृष्टा, मंत्रों के दृष्टा, ऋषयो मंत्र दृष्टारः, वेदों में कहा गया है, वेदों के जो ऋषिगण हैं वो मंत्रों के दृष्टा हैं, मंत्रों के रचयिता हैं। मंत्रों को उन्होंने भली भांति अनुभव करके उत्पन्न किया है, मन में अनुभव किया है और दुनिया के या संसार के कल्याण के लिए रचा है। तो मंत्र दृष्टा। अन्य जन शीघ्रं वदतु अग्रे चेत। हाँ, वेत्ता अर्थात जानकार, याता जानकार, वेत्ता जानकार। हाँ भवान् व्याकरणस्य वेत्ता अस्ति। हाँ हाँ, भवति, वाक्यं भवति। विधाता अर्थात ब्रह्मा। दृष्टा, दृष्टि शब्द दृष्टा, दृष्टा द्रष्टारौ द्रष्टारः। ऋषिः मंत्रद्रष्टा अस्ति, ऋषयः मंत्रद्रष्टारः सन्ति। नेता नेतारौ नेतारः, अधिवक्ता अधिवक्तारौ अधिवक्तारः, विजेता विजेतारौ विजेतारः इत्यादि रूपं चलति। अग्रे चलामः। कपिः किं करोति? किमपि न अस्ति। पश्यति। हाँ, कपि स्तः द्विवचने कपि, कपयः बहुवचने। पठतु। महोदय, कपि कषयः। महोदय अहं पठामि। हाँ, वदतु। कपिः अस्ति, कपि स्तः, कपयः सन्ति। हाँ, चलतु। गिरिः गिरि गिरयः। गिरिः अर्थात हाँ, गिरयः। हाँ, पर्वत। ऋषिः ऋषि ऋषयः। यति अर्थात यतिः मुनि, मुनि यति ऋषि। यतिः यतिः यति यतयः। यतिः अर्थात योगी, मुनि। मुनिः अस्ति। चलतु अत्र पठतु जल्दी, शीघ्रं शीघ्रं महोदय, वदतु। महोदय सारथी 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 सारथयः, अस्ति असि असयः, व्याधि व्याधि व्याधयः, निधि निधि निधयः। हाँ, आलोक मिश्रा। मिलिंद जी होल। निधिः निधि निधयः। महोदय अली अलिः अली अलियः। महोदय आलोक इसके बाद वदतु अहं। उपाधि उपाधयः। चटनी नाय। मुनिः मुनि मुनयः। हाँ महोदय। अली अर्थ को अर्थ महोदय? सारथी सारथी सारथयः। अतिः असि असयः। व्याधि व्याधि व्याधयः। तलवार। राजा नरसिंह। अली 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 का मतलब भंवरा, भ्रमरा। नहीं क्या होता भूल जाऊंगे। उपाधि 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 उपाधयः। प्रणाम भाई साहब। उपाधि अर्थात पोस्ट पोस्ट अस्ति न महोदय? उपाधि डिग्री इत्यादि, यथा आम्। उत्तर उपाधि अथवा आम्। पदवी अस्ति, जाति पदवी इत्यादि अपि उपाधि। हाँ, विद्यावारिधि एकः उपाधि अस्ति। विद्यावारिधि अर्थात पीएचडी, विद्यावारिधि एकः उपाधि अस्ति। एमए अर्थात स्नातकोत्तरः एकः उपाधि अस्ति। ऋषीणां कृते अंजलि ददाति। पुष्पांजलिं पुष्पांजलिः। चलतु अग्रे किमस्ति? तरुः।
स्तः तरवः सन्ति एकवचने तरु द्विवचने मुंह पर तरु। रमाल के बाद बात आ रही है। तरु तरवः तरवः अस्ति स्तः सन्ति तथैव ईशुः अर्थात बाण आपने तो सुनाई एकः बाणः द्वौ बाणौ अस्ति बहवः बाणाः स्तः ईशु सन्ति। अस्ति ईशु स्तः ईशवः सन्ति वदतु ले जाओ ईशु अस्ति ईशु स्तः ईशवः सन्ति अरे तो आनंद हिंदू अस्ति हिंदू स्तः हिंदवः सन्ति भारतदेशे हिन्दवः सन्ति हम तो ऐसे हाँ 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 देशे अपि हिन्दवः सन्ति सर्वत्र हिंदवः सन्ति भीरु अर्थात कायरः डरपोक भीरुः गायरः न भवतु डरपोक मत बनो भीरुः भीरुः भीरवः अस्ति। सन्ति काय रोज ग्रेपिडवेस दुर्जनः भीरुः अस्ति अग्रे चलतु विष्णु शब्दस्य रूपं पठतु नाम शीघ्रं कथं? शीघ्रं 3 दिन को विष्णु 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 विष्णवः शंभु शंभु शंभवः शिशु शिशु शिशवः साधु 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 साधवः क्रीडापटु क्रीडापटु क्रीडापटवः क्रीडापटु कष्ट खेल में सहिष्णु कष्ट सहिष्णु तो आधा नाम रखो ना रखो अभी कष्ट सहिष्णु कष्ट सहिष्णु कष्ट सहिष्णवः भिक्षु भिक्षु भिक्षुवः दयालु दयालु दयालुवः नरसु नरसु हर्षवः सुनु सुनु सुनवः शत्रु शत्रु शत्रवः जन्तु जन्तु जन्तवः उत्तमं सोनु यानी पुत्र बेटा सोनु पांडे जी ने 3 लवः दिन रामस्य हुआ है सोनुः पांडे जी ने कौन पांडे वदतु दिनेश पांडे अग्रे पठतु दिनेश जी ने पठतु न पश्यतु अभिनेता अस्ति अभिनेता कः अस्ति अभिनेता अस्ति नाम किम् अस्ति अहम न जान अभिनेता अस्ति अभिनेता अस्ति अभिनेता अस्ति द्वौ ऐसा साउथ बॉलीवुड के अस्ति अभिनेतारौ स्तः तारः सन्ति महोदय ऐसा साउथ से विलन अस्ति चलतु विधाता ब्रह्मा रचने वाला विधातारौ विधातारः विधाता विधातारौ विधातारः श्लोक विधाता अस्ति विधातारौ स्तः विधातारः सन्ति सन्ति उत्तमं श्लोक स्मार्तारौ स्तः श्लोक स्मार्तारः सन्ति चले अग्रे एक चित्रम् एकः शब्दः अस्ति कष्टशास्त्रं कर्तारौ कर्तारः वक्ता वक्तारौ वक्तारः श्रोता श्रोतारौ श्रोतारः नेता नेतारौ नेतारः जेता जेतारौ जेतारः वेता वेतारौ वेतारः अभिवक्ता विवक्तारौ वक्तारः विजेता विजेतारौ वेत्ता अद्वैता- जानने वाला अभिनेता अभिनेतारौ अभिनेतारः अध्येता अध्येतारौ अध्येतारः अभियन्ता अभियन्तारौ अभियन्तारः पिता पिता पितरः धात्री धातारौ धातारः जामाता जामातारौ जामातारः मातरः मातरौ मातरः तो जा मातारः नास्ति जा मातरः भ्राता भ्रातारः जामातरः नास्ति। भ्रातरौ भ्रातरः एवं परीक्षायाम् आगच्छति भ्रातरौ भ्रातरौ द्विवचने किं भवति भ्रातरौ। भ्रातरौ भवति अथवा भ्रातरौ भवति भ्रातरौ पितरौ भवति अथवा पितारौ भवति तो अत्र पश्यतु अभियन्तारौ अध्येतारौ अभिनेतारौ अधिवक्तारौ वेत्तारौ जेतारौ नेतारौ श्रोतारौ वक्तारौ कर्तारौ उपरि ये शब्दाः सन्ति तत्र मध्ये आ अस्ति अधः आ नास्ति अ अस्ति पितरौ भ्रातरौ जामातरौ सगे संबंधी में प्रायः ऐसा ही होता है कि बीच में अ रहता है चमसेन खादति शिशु चमसेन खादति किमपि रोचते साधन के अर्थ में चमसेन तृतीया भवति
और रोचते यानी चतुर्थी, तो चतुर्थी होती है। रुच्यर्थानां प्रियमाणः। हाँ हाँ, पुनः बता तो। रुच्यर्थानां प्रियमाणः ऐसे करके कोई सूत्र है। तो चतुर्थी भवती, यानी कि रोचते अगर आ जाए तो चतुर्थी करना ही है। उसके पहले हाथी को अच्छा लगता है, किसको अच्छा लगता है? जिसको जो चीज़ अच्छा लगे उसमें चतुर्थी करें। हाथी को अच्छा लग रहा है तो हाथी शब्द या गज में चतुर्थी कर दें। गणेश जी को लड्डू अच्छा लगता है, गणेशाय मोदकम रोचते, मित्राय मधुरम रोचते, पिपीलिकायै गुडम गुडः रोचते, रोचते। युवत्यै व्याकरणम रोचते। तो इस तरह से वाक्य निर्माण हो सकता है। हाँ, कोई पढ़े एक वाक्य दो वाक्य। युवत्यै ब्यूटी पार्लरं रोचते। इक्षुदण्डः रोचते। हाँ, और मित्राय तो लगभग मधुरम सब समाप्त रोचते। ही हो जाएगा। कस्मै नवनीतम रोचते, कृष्णाय कृष्ण शब्द से चतुर्थी करो तो कृष्णाय नवनीतम रोचते। वेणुवादनम, कृष्णाय राधा नवनीतम शब्द रोचते। राधायै वेणुवादनम वेणु। रोचते। रुक्मिण्यै पारिजात पुष्पम रोचते, रुक्मिण्यै। रुक्मिण्यै। तो चतुर्थी कैसे रूप चलेगा उसको याद करना पड़ेगा। कृष्णाय, राधायै, रुक्मिण्यै, रुक्मिण्यै पारिजात पुष्पम रोचते। शिवाय नमः, नमः के योग में चतुर्थी करनी चाहिए। मित्राय नमः, नमः स्वस्ति स्वाहा अलमसड योगाच्च। स्वस्ति स्वाहा सुधा अलमसड योगाच्च। तो पाणिनि ने सूत्र बनाया, लेकिन यहाँ सूत्र के बजाय व्यवहार दिखाया जा रहा है। थोड़ा छोटे छोटे टुकड़ों में बांट कर पढ़ाया जा रहा है कि नमः आ जाए तो चतुर्थी कर दीजिए। कस्मै नमः, सूर्याय नमः, अंबिकाय नमः। करने के अर्थ में, द्रोह करने के अर्थ में, ईर्ष्या करने के अर्थ में चतुर्थी। हाँ, किम करोति कृष्णः कृष्णः कंसाय क्रुद्धयति। कृष्णः कंसाय क्रुद्धयति। भाजपा पक्षः कांग्रेस कृष्णः मुष्टिकाप्रहारं करोति। द्वितीय छात्रा प्रथम छात्रा ईर्ष्यति क्रुद्धयति। छात्राय पृच्छति। कक्षायां प्रथम स्थानं यः प्राप्नोति तो द्वितीय छात्रा पृष्ठतः चलति तो करोति तो ईर्ष्यति। द्वितीय छात्रा प्रथम छात्राय, तो जिससे ईर्ष्या हो रही उसमें चतुर्थी। प्रथम छात्रा ईर्ष्यति। स्वामी सेवक से ईर्ष्या करता है तो स्वामी सेवकाय ईर्ष्यति। तुम वो ले लेना अपनी पूजा जहाँ कर ले रहे थे। वसठ पुत्राय वसस्ति, मल्लाय मल्ल। अलम के योग में भी चतुर्थी होती है। रावणाय रामः किम अस्ति, रावणः रामः महिलायै ईर्ष्यति। अहम का चतुर्थी क्या करेंगे? मह्यम, मह्यम पायसम यानी खीर रोचते, तुभ्यम मिष्टान्नम न रोचते। नमः स्वस्ति, हाँ सूत्रम आगच्छति। क्रोधयत दुर्हयत ईर्ष्यति, ये दो शब्द लिखे हुए, इनके योग में चतुर्थी लाना है। हाँ, ये कहानी आ गई। चतुर श्रृंगाल क्या करता है? एकम वनम अस्ति। पठतु एक बार शीघ्रम। एक वन अहम अतः अहम रोदनम करोमि। सिंह पृच्छति स अन्यः सिंहः कुत्र अस्ति। श्रीरामः वदति तत्र निवासं करोति। सिंहः वदति अहं तत्र गत्वा पश्यामि। उसके बाद फिर दूसरे बोले, तब ऐसे हो सकता है। एक ही बार दो लोग बोलेंगे तो आवाज परस्पर टकराएगी।
श्रीगालः वदति समीपे एकः कूपः अस्ति सः तत्र निवासं करोति सिंहः वदति अहं तत्र गत्वा पश्यामि तं सिंहं मारयामि श्रीगालः वदति दूसरे को दे दीजिए। सिंहं हाँ, अहं तं दर्शयामि ना, अब जितने श्रीगालः दूसरे को दे दें। आं महोदय हाँ, श्रीगालः वदति श्रीमान् आगच्छतु अहं तं दर्शयामि श्रीगालः सिंहं कूपस्य समीपं नयति कूपजलं दर्शयति सिंहः तत्र स्वप्रतिबिम्बं पश्यति सः कूपेन गर्जनं करोति कूपात् ध्वनिः भवति तम् अन्य सिंहः इति सः चिन्तयति पितः सिंहः कूपे कूर्दनं करोति सः तत्र एव मृतः भवति एवं श्रीगालः स्वचातुर्येण आत्मरक्षणं करोति। हाँ, वदतु। अहं वदामि महोदय वेदेन वाचा विद्या विद्यया प्रकारे विनयेन युक्ते नरो भवति पूजितः। नरो भवति हाँ, अर्थ वेशेन वसु सपा वसु अर्थम वदतु गुरांश जी। वेदेन वाचा विद्या पांच चीजों से आदमी की शोभा बढ़ जाती है। कौन कौन पांच चीजें? हाँ, वेश से शरीर अच्छी हो, उससे वाणी से, विद्या से, विनय से। ये पांच शब्द ऐसे हैं जिनके आरंभ में व आया है, तो वकार है पांच। तो पांच वकारों से युक्त जो मनुष्य होता है वह संसार में पूजित होता है। उसका वेश भूषा सुंदर हो, शरीर उसके स्वस्थ हो, वाणी उसकी मधुर और सत्यवाणी हो, विद्या से संपन्न हो और विनय पूर्वक विनय का गुण उसके अंदर हो, तो ये सब उसको महान बनाएंगे। तो इसके बाद शांति मंत्र बोलें जल्दी से। संपन्ति अहं वदामि सर्वे विदित्वा वदामः हम सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखमाप्नुयात्। पहले शुरू करें तो सुखिनः सर्वे रुक जाए, निरा- दूसरे लोग साथ में चलेंगे। सर्वे भवन्तु सुखिनः। अब दोहराएं सभी लोग। सर्वे भवन्तु सन्तु निरामयाः शुभ रात्रि। नमो नमः शुभ रात्रि।